श्री श्रीदुर्गापरमेश्वर्यै नमः अस्य श्री श्रीदुर्गाष्टोत्तरशतनामस्तोत्रमालामन्त्रस्य ब्रह्मा महेश्वरः ऋषयः दुर्गा परमेश्वरी देवता ह्राम् बीजम् ्रीं शक्तिः ह्रूं कीलकम् सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः ॐ सत्यासाध्या भवप्रिता भवानी भवमोचनी आर्या दुर्गा जयाचार्या त्रिनेत्राशूलधारिणी पिनाकधारिणी चित्रा चण्डघण्टा महातपः मनोबुद्धिरहङ्कारा चिद्रूपा च चिदाकृतिः अनन्ता भाविनी भव्या ह्य भव्या च सदा गतिः शाम्भवी देवमाता चिन्ता रत्नप्रिया तथा सर्वविद्या दक्षकन्या दक्षयज्ञविनाशिनी अपर्णानेकवर्णा च पाटला पाटलावती पट्टाम्बरपरिधाना कलमञ्जिरञ्जिनी ईशानी च महाराज्ञी य प्रमेय पराक्रमा रुद्राणी क्रूररूपा च सुन्दरी सुरसुन्दरी वनदुर्गा च मातङ्गी मतङ्गमुनिकन्यका ब्राह्मी माहेश्वरी चैन्द्री कौमारी वैष्णवी तथा चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः विमला ज्ञानरूपा च क्रिया नित्या च बुद्धिदा बहुला बहुलप्रेमा महिषासुरमर्दिनी मधुकैटभहन्त्री च चण्डमुण्डविनाशिनी सर्वशास्त्रमयी चैव सर्वधानवघातिनी अनेकशस्त्रहस्ता च सर्वशस्त्रास्त्रधारिणी भद्रकाली सदा कैशोरी युवतिर्यतिः प्रौढा प्रौढा वृद्धमाता घोररूपा महोदरी बलप्रदा घोररूपा महोत्साहा महाबला अग्निज्वाला रौद्रमुखी काला रात्रि तपस्विनी नारायणी महादेवी विष्णुमाया शिवात्मिका शिवदूतीकराली च यनन्ता परमेश्वरी कात्यायनी महाविद्या महामेधा स्वरूपिणी महामेधास्वरूपिणी सरस्वती चैव सावित्री ब्रह्मवादिनी सर्वतत्त्वैकनिलया वेदमन्त्रस्वरूपिणी इदं स्तोत्रं महादेव्याः नाम्नाम् अष्टोत्तरं शतम् यः प्रयतो नित्यं भक्तिभावेन चेतसा शत्रुभ्यो न भयं तस्य तस्य शत्रुक्षयं भवेत् सर्वदुःखदरिद्राच्च मुच्यते ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां कन्या च लभते वरं ऋणी ऋणाद्विमुच्येत पुत्रो लभते सुतम् रोगाद्विमुच्यते रोगी सुखमत्यन्तमश्नुते भूमिलाभो भवेत् तस्य सर्वत्र विजयी भवेत् सर्वान् कामान् अवाप्नोति महादेवी प्रसादतः कुङ्कुमैर्बिल्वपत्रैश्च सुगन्धैरक्तपुष्पकैः रक्तपत्रैर्विशेषेण पूजयन् भद्रमश्नुते इति श्रीदुर्गाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम् ॐ श्री, श्री परमेश्वर्यै नमः